ಚಾನಲ್ ಪ್ರೇಕ್ಷಕ ಮಹಾಶಯ ಸ್ವಾಗತಂ ಶ್ರೀ ಮಂಗಲ ಗೌರಿ ಅಷ್ಟೋತ್ತರ ಶತನಾವಲಿ ಓ ಗೌರ್ಯೈ ನಮಃ ಗಣೇಶ ಜನನ್ಯ ನಮಃ ಗಿರಿಜ ತನುದ್ಭವಾ ಗುಹಾಂಭಿಕಾ ನಮಃ जगन्मात्रे नमः ॐ गङ्गाधरकुटुम्बिन्यै नमः ॐ वीरभद्रप्रसुवे नमः ॐ विश्वव्यापिन्यै नमः ॐ विश्वरूपिण्यै नमः ॐ ॐ अष्टमूर्त्यात्मिकायै नमः ॐ अष्टमूर्त्यात्मिकायै नमः ॐ कष्टदारिद्र्यशमन्यै नमः ॐ शिवायै नमः ॐ शाम्भव्यै नमः ॐ ॐ शाङ्कर्यै नमः ॐ बालायै नमः ॐ भवान्यै नमः ॐ भद्रदायिन्यै नमः ॐ माङ्गल्यदायिन्यै नमः सर्वमङ्गलायै नमः ॐ मञ्जुभाषिण्यै नमः ॐ महेश्वर्यै नमः ॐ महामायायै नमः ॐ मन्त्राराध्यायै नमः नमः ॐ हेमाद्रिजाय नमः ॐ हेमवत्यै नमः ॐ पार्वत्यै नमः ॐ पापनाशिन्यै नमः ॐ शजायै नमः ॐ नित्यायै नमः ॐ निरीशायै नमः ॐ निर्मलायै नमः ॐ अम्बिकायै नमः ॐ संसेव्यायै नमः ॐ माणिन्यै नमः ॐ मेनकात्मजाय नमः ॐ कुमार्यै नमः ॐ कन्यकाय नमः ॐ दुर्गायै नमः कलिदोषनिषूदिन्यै नमः ॐ कात्यायिन्यै नमः ॐ कृपापूर्णायै नमः ॐ कल्याण्यै नमः ॐ कमलार्चितायै नमः ॐ सत्यै नमः ॐ मय्यै नमः ॐ सौभाग्यदायै नमः ॐ सरस्वत्यै नमः ॐ अमलायै नमः ॐ अमरसंसेव्यायै नमः अन्नपूर्णायै नमः ॐ अमृतेश्वर्यै नमः ॐ अखिलागमसंस्तुताय नमः ॐ मङ्गलादेव्यै नमः ॐ बाल्याराधितभूतेशाय नमः ॐ भानुकोटिसमद्युतये नमः ॐ हिरण्मयै नमः ॐ परायै नमः ॐ सूक्ष्मायै नमः शीतांशुकृतशेख नमः हरिद्राकुङ्कुमाराध्याय नमः ॐ सर्वकालसुमङ्गल्यै नमः ॐ सर्वभोगप्रदायै नमः ॐ सामशिखायै नमः वेदान्तलक्षणाय नमः ॐ कर्म ब्रह्ममय्यै नमः ॐ कामकलनाय नमः ॐ काङ्क्षितार्धाय नमः चन्द्रार्कायितताटङ्कायै नमः ॐ चिदम्बरशरीरिण्यै नमः ॐ चक्रवासिन्यै नमः ॐ देव्यै नमः ॐ कामेश्वरपत्न्यै नमः ॐ कमलायै नमः ॐ मारारातिप्रियार्धाङ्गै मार्कण्डेयवरप्रदायै नमः ॐ पुत्रपौत्रवरप्रदायै नमः ॐ पुण्याय नमः ॐ पुरुषार्धप्रदायिन्यै नमः ॐ सत्यधर्मरतायै नमः ॐ सर्वसाक्षिण्यै नमः ॐ शशाङ्करूपिण्यै नमः ॐ श्यामलायै नमः ॐ बगलायै नमः ॐ चण्डाय नमः ॐ मातृकायै नमः ॐ भगमालिन्यै नमः नमः ॐ विरजायै नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः ॐ प्रत्यङ्गिराम्बिकाय नमः ॐ आर्यायै नमः ॐ ॐ दाक्षायण्यै नमः ॐ दीक्षायै नमः ॐ सर्ववस्तुत्तमोत्तमायै नमः ॐ शिवाभिधानाय नमः ॐ श्रीविद्यायै नमः प्रणवार्धस्वरूपिण्यै नमः ॐ हींकार्यै नमः ॐ नादरूपिण्यै नमः ॐ त्रिपुरायै नमः ॐ त्रिगुणायै नमः ಈಶ್ವರ್ಯೈ ನಮಃ ಓಂ ಸುಂದರಿಯೈ ನಮಃ ಓಂ স্বর্ণಗೌರ್ಯೈ ನಮಃ ಓಂ ಷೋಡಶಾಕ್ಷರ ದೇವತಾಯೈ ನಮಃ ಇತಿ ಶ್ರೀ ಮಂಗಳಗೌರಿ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు షేర్ చేయండి అలాగే